खण्डं वारणाण्डं परवरविरटं डम्पडम्पोरुडम्बम् डिं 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 डिडिम्बं दहमभिवहमैर्झम्पैर्झम्पैश्च झम्पैः तुल्यास्तुल्यास्तु तुल्याः धुमु धुमु धुमुकैः कुङ्कुमाङ्कैः कुङ्कुमाङ्कैः एतत्ते पूर्णयुक्तम् अहरः करः पातु मां नारसिंहः शङ्खं चक्रं च चापं परशुमधमिशं शूलपाशाङ्कुशास्त्रम् बिभ्रन्तं वज्रकेटं हलमुसलगदा कुन्तमत्युग्रदंष्ट्रम् ज्वालाकेशं त्रिनेत्रं ज्वलदलनिभं हारकेयूरभूपम् वन्दे प्रत्येकरूपं परपदनिवसः पातु मां नारसिंहः झं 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 झकारं झष झष झषितं चानुदेशं झकारम् हुं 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 हकारं हरितकहसा यन्दिशे वम्बकारम् वं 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 वम्बकारं वदनदलिततं वामपक्षं सुपक्षं लं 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 लकारं लघुवणविजयः पातु मां नारसिंहः भूतप्रेतपिशाचयक्षगणशः देशान्तरोच्चाटनाचोरव्याधिमहाज्वरम् भयहरं शत्रुक्षयं निश्चयम् सन्ध्याकालजपं तमष्टकमिदं सद्भक्तिपूर्वाधिभिः प्रह्वादेव परोपस्तु जयिता सत्पूजितां भूतये।